व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यमिति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। स्थानिपदादेशो नलविधौ इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। अत्र अलविधि इत्यस्मिन् विषये विचारः यस्तने सञ्जातः यदत्र चत्वारः समासाः भवन्ति। अलाविधिः अलविधिः, अलः परस्य विधिः अलविधिः, अलः विधिः अलविधिः, अलिविधिः अलविधिः। एतेषां समासानां स्वरूपं कीदृशं वर्तते, किञ्च एतेषां योगिता इति विषये सर्वं विचारितं वर्तते। अधुना भाष्यकारः विचारयति स्थानिवदादेशो नलविधौ इति सूत्रम् आवश्यकमस्ति न वा, अर्थात एतत्सूत्रं प्रत्याख्यातव्यं वा अथवा आश्रयणीयं वा इत्यस्मिन् विषये चर्चा भवति। किमर्थं पुनरिदमुच्यते, इदं सूत्रं किमर्थमुच्यते इत्यर्थः, एतस्य का आवश्यकता वर्तते। कैयटः तत्र प्रयोजन विषये कथयति। स्थान्यादेश पृथक्त्वात् आदेशे स्थानिवद् अनुदेशो गुरुवद् गुरुपुत्र इति यथा। एतस्य व्याख्यानं विदधाति भाष्यकारः। अन्यः स्थानिः अन्यः आदेशः, अर्थात स्थान्यादेशयोः परस्परं तत्र तादात्म्यं नास्ति, एकत्वं नास्ति, अपितु उभयोः भिन्नं स्वरूपं वर्तते। स्थानी अन्यः, आदेशः अन्यः। तेन किं भवति, तेन अत्र स्थान्यादेश देशयोः पृथक्त्वात् एतस्मात् कारणात् स्थानिकार्यम् आदेशे न भवति, न प्राप्नोति इति भाष्यकारः व्याख्यातवान्। यतो हि यदा यः स्थानी स एव आदेशः एवं रूपेण कश्चन विचारः स्यात् तर्हि स्थानिवत् कार्यम् आदेशेऽपि स्यात्, किन्तु स्थानी अपि भिन्नः, आदेशः अपि भिन्नः। तो स्थान्यादेशयोः पृथक्त्वात् एतस्मात् कारणात्, यतो हि तत्र भिन्नं भिन्नं स्वरूपं वर्तते, भिन्नं भिन्नं तेषां स्थितिः वर्तते, तस्मात् हेतोः स्थानिकार्यम् आदेशे न प्राप्नोति। अर्थात् स्थानिम् उद्दिश्य यत् कार्यं वर्तते, स्थानिनम् उद्दिश्य यत् कार्यं वर्तते तत् कार्यम् आदेशे भविष्यति। प्रश्नः भवति, कथं न भवति, कः दोषः, तत्र को दोषः। उच्यते आङ्गो यमः इति आत्मनेपयं भवति इति हन्तेरेव स्यात् बधेर्न स्यात्, इष्यते च बधेर्वि स्यात् इति। तच्च अंतरेण यत्नं न सिद्ध्यति, तस्मात् स्थानिवदनुदेशः एवमर्थम् इदमुच्यते। सूत्रमस्ति आङ्गो यमः न, आङ् पूर्वकः यः, यम धातु हन धातु, तस्मात् आत्मनेपदस्य नियमनं भवति, परस्य पदस्य नियमनं भवति।
आत्मपदम भवति इति हन्तेरेव स्यात्। तेन किं भवति? आंगो हेम इति सूत्रेण यत् आत्मपदस्य नियमनं भवति, यतो हि सूत्रे हनधातोः श्रवणं वर्तते, यमधातोः श्रवणं वर्तते, तो तेभ्यः धातुभ्यः एव आत्मपदस्य नियमनं भविष्यति, अन्येषां न भविष्यति इति तात्पर्यम्। तेन यदा हनधातोः स्थाने बध इति आदेशः भवति तस्मिन् समये अत्र आत्मपदं न भवितुमर्हेत्। एतदर्थम् अत्र तस्य प्रयोगस्य सिद्धये इष्यते च बधेर् पश्चात् अर्थात् बध धातोः विहितः धातोऽपि तत्र लट् लकारे सति अनेन सूत्रेण आत्मपदस्य नियमनं स्यात्। बधे तच्च अंतरेण यत्नं न सिद्ध्यति। यत्नम अर्थात सूत्रम, तत्र तच्च अंतरेण यत्नम अर्थात बिना उपायम, बिना उपायः कः वर्तते? आंगोयम हनः इति सूत्ररूपः उपायः वर्तते। तच्च करणीयम् एवं अर्थमिदम् उच्यते। अतएव एतस् सूत्रस्य आवश्यकता वर्तते, एतत् सूत्रं तत्र करणीयम्। गुरुपद गुरुवद गुरुपुत्र इति यथा, उदाहरणे दत्तम्, यथा गुरुवत् व्यवहारः गुरुपुत्रे भवति। पुत्र भवति, गुरुवद अस्मिन् गुरुपुत्रे वर्तितव्यम्। गुरुवद अस्मिन् गुरुपुत्रे वर्तितव्यम्। एतस्य तात्पर्यं किं वर्तते? भाष्यकारः स्वयमेव तत्सर्वं स्पष्टयति। गुरौ यत् कार्यं तद् गुरुपुत्रेति दिश्यते। अर्थात गुरु विषये शिष्यस्य यः व्यवहारः भवति तस्य व्यवहारस्य अतिदेशः आरोपः गुरुपुत्रेऽपि क्रियते। तथैव सम्मानः, तथैव तत्र व्यवहारः, पूज्यत्व व्यवहारः तथैव क्रियते इत्यर्थः। एवं इहापि स्थानि कार्यम् आदेशे अतिदिश्यते। यथा आदेशं स्थानिनम् उद्दिश्य यत् कार्यं तत्र विधीयते तत् कार्यम् आदेशम् उद्दिश्यापि विधातुं शक्यते इत्यर्थः। एवं इहापि स्थानि कार्यम् आदेशे इत्यस्य तात्पर्यं वर्तते। एवं भाष्यकारः कात्यायन रीत्या एवं भूतं व्याख्यानं दत्तवान्। पुनः भाष्यकारः कथयति नैतत् अस्ति प्रयोजनम्। अर्थात अत्र आदेशे स्थानिवद धर्मस्य, स्थानिनिष्ठ धर्मस्य यः आरोपः तदर्थम् एतत् सूत्रं यत् आवश्यकं वर्तते तन्न। अर्थात आंगो यमहनः इति यत् प्रयोजन रूपेण अत्र प्रदत्तं वर्तते तदपि न समीचीनं वर्तते। सूत्रं विनैव एतत् कार्यं सिद्धं स्यात्। प्रश्नः भवति कथं? तत्सर्वम् आदाय एव भाष्यकारः कथयति नैतदस्ति प्रयोजनं लोकतः एतत् सिद्धं। तद्यथा लोके यो यस्य प्रसंगे भवति लभते असौ तत्कार्याणि। प्रसंगा स्थानं च प्रसंग यो यस्य स्थाने भवति। तो लोके यो यस्य प्रसंगे भवति अर्थात यो यस्य स्थाने भवति लभते असौ तत्कार्याणि। तत्कार्याणि तद विषयक कार्याणि
लभते तत् अन्यत् सर्वं लभते। यथा उपाध्यायस्य शिष्यः याज्ञकुलानि गत्वा अग्रासनादीनि लभते। यथा उपाध्यायः स्वकीयेषु यजमानेषु गृहे गच्छति तदा तस्य भूयान् सम्मानः भवति। किन्तु कदाचित् कार्यान्तरे व्यासक्तः स न गन्तुमर्हति तत्र, तर्हि स्वकीयं शिष्यं तत्र प्रेषयति। तस्यापि सम्मानः शिष्यस्यापि तत्र उपाध्यायवत् भवति इत्यर्थः। तत् याज्ञकुलानि गत्वा अग्रासनादीनि लभते, अग्रासनं लभते इत्यर्थः। तो अनेन किम् आयातम्? यथा लोके यस्य प्रसंगे यः गच्छति तद्वत् व्यवहारं स्वतः एव प्राप्नोति, एषा तत्र काचन व्यवस्था स्वयमेव वर्तते। तर्हि तयैव व्यवस्थयैव अत्रापि स्थानिकार्यम् अर्थात् स्थान उद्देश्य यत् कार्यं तत् आदेशेपि भवेत् लौकिक रीत्यैव, तदर्थं सूत्रस्य आवश्यकता नास्ति तात्पर्यम्। एवं रूपेण एतस्मिन् विषये समाधानं भाष्यकारः दत्तवान्। यद्यपि तावल्लोक एष दृष्टान्तरदृष्टान्तस्यापि तु पुरुषारम्भो निवर्तको भवति। भाष्यकारः अत्र कथयति, भवतु नाम एतादृशं भवतां व्याख्यानं जातम्, तथापि अयं यः दृष्टान्तः लोके दृष्टः, किन्तु दृष्टान्तस्यापि तु पुरुषारम्भो निवर्तको भवति। सः दृष्टान्तोऽपि केनापि कृतः स्यात्, येन तादृशः दृष्टान्तः दृश्यते, तदनुरोधेन तत्तत् कार्यं साध्यते। दृष्टान्तस्य पुरुषारम्भः निवर्तको भवति। अतः कथयति भाष्यकारः, अस्ति वा इह कश्चित् पुरुषारम्भः? अस्ति, इह नाम एतस्मिन् शास्त्रे अस्थानियुदादेशो नलविधौ इति विषये कश्चित् पुरुषारम्भः अत्र वर्तते वा, अर्थात् केनापि अयं विषयः तत्र व्याख्यातः वर्तते वा? भाष्यकारः कथयति, अस्तीह, अस्तीत्याह। कः स्वरूप विधिर्नाम, यत्र स्वरूप विधिर्भवति तत्र भवति। हन्तेरात्मनेपदम् उच्यमानं हन्तेरेव स्यात् बधेर्न स्यात्। अर्थात एवं भूतः स्वीकारे, स्थानादेशभाव स्वीकारे, तत्र हन्तेरेवात्मनेपदम् उच्यमानं हन्तेरेव स्यात्। हन्तेः अर्थात हन धातुम् उद्देश्य उच्यमानं यत् आत्मनेपदम् आत्मनेपदस्य नियमनं तत् तत्र हन धातोरेव स्यात्, बधेर्न स्यात्। इष्यते च बधेरपि भवेत् इति कृत्वा अत्र एतत् सूत्रम् आरभ्यते इत्यर्थः। एषः पुरुषारम्भः अत्र विद्यते। एवं तर्हि आचार्यप्रवृत्तिर्ज्ञाप्यते स्थानिवदादेशो भवतीति यदुक्तं युष्मदस्मदो रनादेशे इत्यादेशे प्रतिषेधं शास्ति। अत्रापि कश्चन प्रमाण विशेष अत्र वर्तते। तत्र तत्र युष्मदस्मदो रनादेशे इति सूत्रं वर्तते। अनेन किम् आयाति? युष्मद शब्दम् उद्देश्य अस्मद् शब्दम् उद्देश्य यत् कार्यं प्राप्यते तत् कार्यं तयोः अनादेशे भवति। अनेन आयाति आदेशेऽपि तावत् कार्यं भवति लोकदृष्ट्या। यदा आदेशे युष्मदस्मदो अनादेशे अनादेशावस्थायां तत्कार्यं प्राप्नोति। अतएव तस्य निषेधाय
युष्मदस्वर अनादेशे इत्यत्र प्रतिषेधः अनादेशे इति प्रतिषेधः तत्र साधितः वर्तते। तेन अत्र किं भवति, कथं कृत्वा ज्ञापकं प्रश्नः भवति। युष्मदसो विभक्तौ कार्यमुच्यमानं कः प्रसंगः यत् आदेशे स्यात्। अर्थात युष्मदसो विभक्तौ कार्यं विभक्तौ परे कार्यमुच्यमानम् अत्र एवं भूतः कः प्रसंगः यत्र आदेशः आदेशे स्यात्, अर्थात आदेशम् उद्देश्य कार्यं प्राप्नोति। पश्यतु आचार्यः स्थानिवदादेशो भवति अतएव प्रतिषेधं शास्ति। अर्थात इसमें विभक्तौ परे कार्यम् उच्यमानं कः प्रसंगो यद आदेशेपि तत्र विभक्तौ कार्यम् उच्यमानं कः प्रसंग यद आदेशे स्यात् एवं भूतः प्रसंगः कः यः आदेशे भवति। पश्यतु तो आचार्यः स्थानिवत् आदेशो भवति, अर्थात शास्त्रकारः यः पतंजलिः भगवान् पाणिनिः एते सर्वेपि आचार्याः किं कुर्वन्ति, एते तत्र एते तत्र पश्यति आचार्यः स्थानिवत् आदेशो भवति, अर्थात् स्थाने उद्देश्य यत् कार्यं तत् आदेशेपि भवति इति जानाति। तो तत् कार्यम् आदेशे न स्यात् अस्थानिनि एव भवति कृत्वा अयं प्रतिषेधः कथितः वर्तते इति तात्पर्यम्। अग्रे तत्र पुनः वर्तते प्रश्नः, इदं तर्हि प्रयोजनम् अनलविधाविति प्रतिषेधं वक्ष्यामि इह माभूत् द्यौः पन्थः स। इदं तर्हि प्रयोजनम् अनलविधौ इति प्रतिषेधं वक्ष्यामि, किन्तु सः प्रतिषेधः द्यौः पन्थः स इति विषये न प्रवर्तते। यथा पूर्वं दिने उक्तं दिव औत् इति सूत्रेण वकारस्य अन्तादेशः भवति, तस्य वकारस्य औकारस्य स्थाने स्थाने भावेन अत्र औत्त्वं साध्यते। तत्र औत्त्वं यः आदेशः तत्र वकारनिष्ठं यत् हल्त्वं तत् अतिदिश्यते। तेन अत्र हल्ग्याविदीर्घास्य कृतं हलि सूत्रेण अत्र सुघटकस्य सकारस्य लोपः स्यात्। तेन द्यौः इत्येव रूपं स्यात्, द्यौ इति रूपं स्यात्। तत्र द्यौः इति न भवेत्। एवं पन्थाः इत्यत्रापि पथिन शब्दः अत्र आत्वं भवति, पन्था इति सूत्रेण थादेशः भवति, तदा पन्थान इति रूपं जायते। अनन्तरं स्वादिकार्यके सति पन्था इति भवति। अत्र यदा आत्वं जायते तस्मिन् समये एव अत्र स्थाने भावात् अत्र संज्ञापयोग सूत्रेण तत्र पन्थान इत्यत्र पन्थाः इत्यत्र नकारस्य लोपः स्यात्। एवं सः इत्यत्र अत्रापि तदो सा सामन्त्ययोः इस सूत्रेण तत्र सकारादेशः अत्र यः सुप्रत्ययः तस्य विसर्गे सति सः इति रूपं निष्पद्यते। अत्रापि स इत्यस्थाने तत्तु प्रकृतिः यदा आरोप्यते स्थाने इति सूत्रेण तदा तस्मात् परस्य तत्र सुघटकस्य सकारस्य अनुज्ञादित रूपेण लोपः स्यात्। एवं रूपेण कार्यं न भवेत् अर्थात् स्थानित भावेन अत्र तादृशी स्थितिः न भवेत् इति कृत्वा अनलविधौ इति प्रतिषेधः कथ्यते। अर्थात् अनलविधौ इति सूत्रेण प्रतिषेधः स्थानित भावः न भवति। अत्र स्थानितादेशो अनलविधौ इत्यत्र अनलविधौ इति सूत्रस्य चरितार्थता विषये तत्र संकितमासीत्। भाष्यकारः कथयति एतदपि नास्ति प्रयोजनम्। एतद् प्रयोजनं भवतु आचार्य प्रवृत्तिर्ज्ञाप्यति अलविधौ स्थानित भावो न भवति इति यद् अयम् अदो जग्धिर्ल्यप्ति किति इति तिकिति इति सिद्धे
ल्यब ग्रहणम करोति तस्मान्नार्थो नेन योगेन। अर्थात यत् प्रयोजनम अत्र दत्तम वर्ते तदपि समीचीनम नास्ति यद्यपि नास्ति प्रयोजनम कथम आचार्य प्रवृत्तिर ज्ञापति अलविधौ स्थान उद्भावो न भवति। आचार्यः यादृशं प्रयोगं कृतवान् तद्दृष्ट्यात्र कथ्यते यत् अलविधौ स्थानोद्भावो न भवति इति। यदयम् आदौ जग्धिर्ल्यक्ति किति एतस्मिन् सूत्रे अत्र आदौ जग्धिर्ल्यक्ति किति, तो आदौ जग्धिर्ल्यक्ति किति तत्र केवलं तिकिति इति रूपं स्यात्। तिकिति इत्येवं सूत्रं क्रियते तेनैव समाधानं स्यात्। कथं समाधानं स्यात्? तिकिति इति उच्यमाने इति तावत् विचारणीयं वर्तते। अत्र एवं स्वरूपं वर्तते। तत्र आदौ जग्धिर्ल्यपि तादौ किति च। अत्र आदौ जग्धिर् स्यात् अर्थात अदधादौ जग्धीति आदेशः स्यात् ल्यपि तादौ किति च। अत्र ल्यपि तादौ किति ल्यप ग्रहणस्य आवश्यकता एव नास्ति। तिकिति इत्येव सूत्रं स्यात्। तर्हि यत्र ल्यप्तं वर्तते ल्यप वर्तते तत्र कित्वं कथं स्यात्? प्रोच्यते तर्हि यत् हत्वा स्थाने ल्यप भवति हत्वा इति सूत्रनिष्ठं यत् तत्र कृत प्रत्ययत्व धर्मः स एव कित्व धर्मः। तो कित्व धर्मः अत्रापि आगच्छेत् स्वयमेव स्यात्। तर्हि अत्र कथं तत्र ल्यप ग्रहणं कृतं वर्तते? तो अत्र यद् ल्यप ग्रहणं कृतं वर्तते तेन ज्ञाप्यते यत् स्थान्युद्देश्यकं कार्यम् आदेशे न भवति। अतएव अत्र ल्यप ग्रहणं चरितार्थं भवति इति रूपेण तत्र चिन्तितं वर्तते। तस्मान्नार्थो अनेन योगेन भाष्यकारः एतस्य योगस्य एवं रूपेण तत्र प्रत्याख्यानं विदधाति। यद्यपि प्रत्याख्यानं नास्ति केवलं तादृशं स्वरूपं प्रदर्श्यते भगवता भाष्यकारेण। अग्रे तादृशः पुनः विचारः भवति। आरभ्यमाणेऽपि एतस्मिन् योगे अलविधौ प्रतिषेधे अविशेषणे अप्राप्तिः तस्य अदर्शनात् इति वार्तिकमस्ति। अत्र किं विचार्यते? अलविधौ प्रतिषेधे असत्यपि विशेषणे समाश्रियमाणे असति तस्मिन् विशेषणे अप्राप्तिः विधेः प्रसीव्य प्रदीव्य किं कारणं तस्यादर्शनात् बलादिरुच्यते न चात्र बलादिं पश्यामः। अर्थात अलविधौ प्रतिषेधे असत्य विशेषणे समाश्रियमाणे असति तस्मिन् विशेषणे विधेः अप्राप्ति। अर्थात यदा अलविधौ
इति अनल विधौ इति प्रतिषेधः न स्वीक्रियते। विशेषणे समाश्रियमाणे विशेषणस्य तत्र समाश्रयणं तत्र भवति चेत् तर्हि विशेषणे तस्मिन् विशेषणे विधेः अप्राप्ति स्यात्। अत्र प्रयोगः भवति प्रसीव्य प्रदीव्य। अत्र सीव धातुः दीव धातुः वर्तते। प्रपूर्वक तक्त्वा प्रत्ययः भवति, स्थाने ल्यब् भवति। अत्र प्रसीव्य इत्यत्र कश्चन दोषः नास्ति। प्रदीव्य इत्यत्र रवरोधाय इति सूत्रेण अत्र दीर्घः भवतेन प्रदीव्य इति जायते। तो अत्र प्रसीव्य इत्यत्र प्रदीव्य इत्यत्र किमस्ति? अत्र एकं तत्र स्वरूपं वर्तते तस्या दर्शनात् बलादिर् अत्र बलादित्वं न स्यात्। यतोहि अत्र बलादित्वस्य अभावात् अत्र इडागमस्य अप्राप्तिः वर्तते तस्या दर्शनात्। अर्थात् बलादिरिच्यते न चात्र बलादिं पश्यामः। अत्र बलादि नास्ति, अतः इडागमादि व्यवस्था न भवितुमर्हति। यद्यपि अत्र स्थानित भावात् अत्र तादृशं स्वरूपं तत्र ज्ञापयितुं शक्यते, तथापि तस्या दर्शनात् तेन ज्ञायते तत्र बलादि इति तत्र विशेषणं वर्तते तस्मिन्। अर्थात् बलादित्वं यदा स्यात् तदैव तत्र इडागमादिकार्यं स्यात्, अन्यथा न स्यात्। अतः भाष्यकारः कथयति न चात्र बलादिं पश्यामः, अत्र बलादित्वं नास्ति इत्यर्थः। ननु चैवम् अर्थम् एव अयं यत्नः क्रियते अन्यस्य कार्यम् उच्यमानम् अन्यस्य यथा स्यात्। अर्थात एवं अर्थमेव अयं सूत्र स्वीकार रूपः यत्नः क्रियते। स्थानिदादेशेन विदिते यत् सूत्रं वर्तते तत् स्वीकार रूपः यत्नः क्रियते यत् अन्यस्य कार्यम् उच्यमानम् अन्यस्य यथा स्यात्। अर्थात अन्यस्य कार्यम् उच्यमानम् अन्यस्य यथा स्यात्। अर्थात अस्थानिनम् उद्देश्य यत् कार्यम् उच्यमानं वर्तते तत् आदेशेऽपि स्यात्। यथा आंगो यम हनः, अत्र हन धातोः यथा आत्मनेपदस्य नियमनं भवति तथैव बद धातोरपि स्यात् इति तात्पर्यम्। उच्यते यत्र सत्यम् एवम् अर्थः यत्नः क्रियते न तु प्राप्नोति किं कारणम्। अर्थात एवमेव अर्थः एवं एतस्य प्रयोजनस्य सिद्धये अयं सूत्र स्वीकार रूपः यत्नः क्रियते किंतु न तु प्राप्नोति। अत्र न प्राप्यते। अत्र किं कारणम्? सामान्यातिदेशे विशेषानतिदेशः इति परिभाषा अत्र ज्ञाप्यते। सामान्ये ही अतिदेश्यमाने विशेषः न अतिदिष्टो भवति। अर्थात् सामान्य धर्मस्य यत्र अतिदेशः क्रियते तत्र विशेष धर्मस्य अतिदेशः न भवति इत्यर्थः। तद् यथा अत्र प्रयोगः क्रियते ब्राह्मणवदस्मिन् क्षत्रिये वर्तितव्यम्। अर्थात तस्मिन् क्षत्रिये ब्राह्मणवद व्यवहारः करणीयः। तो सामान्यं यत् ब्राह्मणस्य कार्यं तत् क्षत्रिय अतिदिश्यते। सामान्य ब्राह्मण कार्यं तत् क्षत्रिय अतिदिश्यते। यद् विशिष्टं तन्नातिदिश्यते। विशिष्टं कार्यं किमस्ति? यद् विशिष्टाय ब्राह्मणाय तत् कार्यं अतिदिश्यते। यथा माठरे कौण्डिन्याय, तो माठरे कौण्डिन्यत्यो वा न तत् अतिदिश्यते। यतोहि तत्र ब्राह्मण विशेषस्य ग्रहणं वर्तते, तथा सामान्यो तत्र न चैतार्थः स्यात्। यद् विशिष्टं बलादेरिति न तदतिरिच्यते। यत् बलादेः विशिष्टम् अस्ति तस्यापि अन्यत्र विचारः न भवति इत्यर्थः।
यद्येवम् अग्रहीत इट ईट इति सिच लोपो न प्राप्नोति। अत्र पुनः एकः अत्र विचारः अत्र दत्तः वर्तते। यतोहि अग्रहीत अत्र इट ईट इति सूत्रेण अत्र सिचः लोपः भवति, सः अत्र लोपः न प्राप्नोति। यतोहि ग्रहो लिटि दीर्घ इत्यनेन दीर्घे कृते सति अत्र दीर्घ विधौ हि तत्र अच परिभाषा उपस्थानात् अचैव स्थानित्वं वर्तते। अत्र सिच लोपो न प्राप्नोति। तदा उच्यते अनल विधा इति पुनरुच्यमाने इहा प्रतिषेधो भविष्यति प्रदीव्य प्रसीव्य विशिष्टम ही एषा अलम आश्रयते वलम नाम इह च प्रतिषेधः न भविष्यति अग्रहीत यतो हि अत्र विशिष्टा हेषा अलनम आश्रयते इटम न इट रूपम अत्र अलव से आश्रयणं वर्तते विशेषस्य इत्यादि। एवं रूपेण अत्र विचारः वर्तते। अग्रेपि अत्र भगवान् भाष्यकारः कथयति यदि तर्हि सामान्यम अपि अतिदिश्यते विशेषश्च, अर्थात यत्र उद्देश्ये सामान्य धर्मस्य अतिदेशेन प्रयोगः सिद्ध्यति तत्र सामान्य धर्मः अतिदिश्यते। यत्र च विशेष धर्मस्य आश्रयणस्य आवश्यकता वर्तते तत्र विशेष धर्मः आश्रियते। सामान्यातिदेशे विशेषानिर्देशः इत्यस्य इति परिभाषां विहाय तत्र स्वातन्त्र्यं कल्पते। सामान्यमपि दिश्यते विशेषश्च, तेन किमायतं तदा उच्यते सत्याश्रये विधिरिष्टः सति च बलादित्वे इटा भवितव्यम् अरुदिताम अरुदितम अरुदित। अर्थात यत्र बलादित्वम् अस्ति तत्र इट् भवति, यत्र बलादित्वं नास्ति तत्र इट् न भवति इत्यर्थः। तो किमतो यत्सति भवितव्यम्, अत्र प्रश्नः भवति। अत्र यत्सति भवितव्यम् अर्थात बलादित्वे सत्येव अत्र कार्यं भवति, एतस्य कथनस्य का आवश्यकता। तदा उच्यते प्रतिषेधस्तु प्राप्नोति अलविधित्वात्। अत्र स्थानिक भावस्य प्रतिषेधः भवति। कथम्? अलविधित्वात्। यत्र अलविधित्वं वर्तते तत्रैव प्रतिषेधः प्रवर्तते। तात्पर्यम् अलविधित्वात् अलविधिरयं भवति तत्र अनल्विधौ इति प्रतिषेधः प्राप्यते। अत्र इट् इति इट तत्र इकारः सः तु अलमात्र वृत्तिधर्मः अस्माद्धेतु अलविधित्वात् अत्र अयम् अलविधि भवति, परतः अत्र अलविधौ इति प्रतिषेधः तत्र प्रवर्तते। तेन तत्कार्यं सिद्ध्यति। एवम् अत्र भाष्यकारः एवं व्याख्याति। अग्रे तत्र वार्तिकं वर्तते नवानुदेशिकस्य निषेधात् इतरेण भावः नवा एष दोषः। किं कारणम्? आनुदेशिकस्य प्रतिषेधात्। अस्त्वत्र आनुदेशिकस्य बलादित्वस्य प्रतिषेधः। स्वाश्रयम् अत्र बलादित्वं भविष्यति नैतद् विविधावहे बलादिर् न बलादिरिति। किं तर्हि स्थानभात् सर्वधातुकत्वमेव एषितव्यम्। अत्र कथयति नवा एष दोषः। किं कारणम्? आनुदेशिकस्य प्रतिषेधः। तो आनुदेशिकस्य अर्थात आतिदेशिकस्य। अतिदेशः एव अनुदेशः। अर्थात यः अतिदेशः कथ्यते स एव अनुदेशः भवति। अनुदेशिकस्य अर्थात आरोपितस्य आतिदेशिकस्य प्रतिषेधः भवति। अस्त्वत्र अनुदेशिकस्य बलादित्वस्य प्रतिषेधः। अर्थात यत्र बलादित्वस्य आरोपः क्रियते तस्य निषेधः भवति, किन्तु यत्र स्वयमेव बलादित्वं वर्तते तत्र कथं निषेधः भविष्यति?
आश्रयम् अत्र बलादित्वं भविष्यति तदा उच्यते नैतद् विविधामहे बलादिर् न बलादिर् अत्र बलादिर् नास्ति अथवा बलादिरस्ति इत्यस्मिन् विषये विवादः नास्ति। तर्हि किमर्थं विवादः वर्तते? स्थानिवद्भावात् सार्वधातुकत्वम् एषितव्यम्। अर्थात यथा स्थानिभावः भवति तदा सार्वधातुकम् आगमिष्यति, यदा स्थानिभावः न भवति तर्हि तत्र सार्वधातुकत्वं नैव आगमिष्यति इत्यातात्पर्यम्। अत्रोच्यते तत्र अनल विधौ इति प्रतिषेधः प्राप्नोति। तर्हि तस्य निवारणं किं स्यात्? तत्र अनल विधौ इति प्रतिषेधः प्राप्नोति अर्थात् अनल विधौ सूत्र तत्र अयं निषेधः तत्र प्रवर्तते इत्यर्थः। अत्र पुनः अग्रे विचारः भवति किं पुनः आदेशिनि अल्याश्रीयमाणे प्रतिषेधो भवति अविशेषेण आदेशे आदेशिनि चौकश्चात्र विशेषः। अयं विचारः यः वर्तते सः तत्र दीर्घः विचारः वर्तते। एतस्य विचाराय तत्र समयः अपेक्षते, अतः अद्य अत्रैव विरम्यते। श्वः एतस्मिन् विषये तत्र सम्यक्तया विचारः भविष्यति। जयतु संस्कृतं, जयतु भारतम्।